स्थापिताकषीः यामिशङ्करसन्दहस्ते विदर्शस्तवे शिवाञ्जलि कृताङ्कुरमाहिगं सेः पुरुषं जगद सुजे नवतसात्मागिरिसात्सावधामते तथा सर्वमिद्यगद यक्ष्मगं सुमनासतो अध्यवोदिभक्ता प्रथमो देव्यो विशगो अहेगुस्सु सर्वान् ब्रह्मयन् सर्वासुदान्यः असौ यस्ताम्र अर्णवत बभ्रुष्वमङ्गलः एके मागुं रुद्राभिता दक्षस्रताः सहस्रसो वै शाकुम्हेण हेमहे असौ यो वसर्पति नीलग्रीवो विलोहितः पदेनं गोपादृसन्नदृसन्धार्यः पदेनं विश्वा भूतानि सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय विदुषे अधो यस्त्वा हन्तेभ्यो करं नमः प्रमुञ्चदन्वनसुभ्योरार्तियोध्याम् यास्वदे समपराता भगवामप अवतत्यधनुस्त्वगं सहस्राक्षसुवे विशेर्यशल्यानां मुखाः शिवानः सुमना भव विजृम्भणकवर्धिनो विशल्यो वानवागं वदा अनेशन्नस्येषव आभुरस्य निसङ्गतिः या देहे तन्मे दुष्टमास्ते बभूव तेतनः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते स्वायुधायानातताय तृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतुरस्मान् वृणक्तु विश्वतः अधुजुस्तवारेऽस्मन्निधेतुं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां जपतये नमो नमः। वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सस्मिञ्जराय द्विषेमदेवतेनां पतये नमो नमः। बभ्लुषाय व्याधिनीनां पतये नमो नमः। हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः। भवस्सहेत्यै जगतां पतये नमो नमः। रोहिताय स्थपतये वृक्षाणां पतये नमो नमः। मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमः। तीनां पतये नमो नमः। कृष्णवीताय धावते सत्त्वानां पतये नमः। नमः सहमाराय निव्याधिन आव्याधिनीनां पतये नमो नमः। कगुवाय निषङ्गिणे स्तेनानां पतये नमो नमः। निषङ्गिण ईशदेमदे तस्कराणां पतये नमो नमः। वञ्चते परिवञ्चते स्थायूनां पतये नमो नमः। निचेरवे परिचरायारण्यानां पतये नमो नमः। सृगाविभ्यो जिघागुं सद्यो मुष्णदां पतये नमो नमः। विषमभ्यो नक्तञ्चरभ्य प्रकुरुन्दानां पतये नमो नमः। कृष्णेशने।